श्रीरामरक्षास्तोत्रम् ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवताम् अनुष्टुप्छन्दः सीताशक्तिः श्रीमद् हनुमान्कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः ध्यानम् ध्यायेदजानुबाहुं धृतशरधनुषं बुद्धपद्मासनस्थं पीतवासोऽवसानं नवकमलदलस्पर्धिं नेत्रप्रसन्नं वामाङ्कारूढसीतामुक కమలోచనం నీరధాభం నానాలంకారదీప్తం ధదతముర జటామండలం రామచంద్రం స్తోత్రం చరిత రఘునాథశ్చి శోటి ఏకైకమక్షరం పుంసాం మహాపాతక వినాశం ధ్యా నీలో पलशामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतूण धनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्रातु माविर्भूतमजं विभुम् रामरक्षा प्राज्ञः पापाग्निं सर्वकामादं शिरो मे राघवः पातु फालं दशरात्मजः कौसल्येयौ दृशौ पातु विश्वामित्रः प्रियश्रुती ग्राणं पातु मुखत्राता मुखं सौमित्रीवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मद्यं पातु करध्वंसी नाभिं जाम्बवदश्रयः सुग्रीवेशयकटिं पातु शक्तिनी हनुमत्प्रभुः ऊरुः रगोत्तमः पातु रक्षः कुलविनाशकृत् जाननी सेतुकृत् पातु जङ्गे दशमुखान्तकः पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सखी पुत्री विजयी विनयीभवेत् पातालभूतलव्योमचारणश्चद्मचारिणीः न द्रष्टमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रक्षितं यः कण्ठे धारयेत् तस्य करस्ता सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिवामहरह रक्षामिवां हरः तथा लिखितवान् प्रातः प्रबुद्धौ बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रीलोकानां रामः श्रीमान् सः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चिरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तपसौ ब्रह्मचारिणौ पुत्रदशरथस्यैतौ भ्रातारौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतम् रक्षकुलौ निहन्तरौ एतां नो रघूत्तमा अत सज्जधनुषा विशुस्पृश्या वक्षया शुगनिषङ्गिनौ रक्षणयाम रामलक्षणावग्रतः पति सुदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणो धरो युवा गच्छन्न मनोरथानच्च मनोरथोऽस्माकम् राम पातु सः लक्ष्मणः रामो दाशरति स्मरो लक्ष्मणानुचरो बलीः काकुत्सह पूर्ण कौसल्ययो रगोत्तमः वेदान्तो वेद्ययज्ञेशपुराण पुरुषोत्तमः जानकीवल्लभ श्रीमानप्रमेय पराक्रमः इत्येतानि जपे नित्यं मद्भक्त्यं श्रद्धयान्वितः अश्वमेधादिकं पुण्यं साम्प्रोप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं तुवन्तिनाभिर्दिव्यर्णेते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिसुन्दरं काकुत्सं करुणावर्णं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय राम रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायै पतये नमः श्रीराम रामरघुनन्दनराम राम श्रीराम रामभरताग्रज राम राम श्रीराम राम राम, श्री राम, राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सकारमचन्द्रः सर्वस्वं मे रामचन्द्रोदयालो नान्यं जानेनैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजां पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोखाभिरामं रणरङ्गधीरम् राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कोजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् अपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भयो भयो नमाम्यहं भर्जनं भवबीजनामर्जनं सुखसम्पदां तर्जनं यमदूतानां रामरामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणा विहता निशाचरचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलय सदा भवतु मे भो राम मामुद्धर श्रीराम राम, राम रामेति रमे रामे मनोरमे सहस्रनामे तत्तुल्यम् रामनामवरानने इति श्रीबुधकौशिकमुनिविरचित श्रीरामरक्षास्तोत्रसम्पूर्णम् श्रीराम जय राम जय जय राम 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 श्रीराम जय राम जय जय राम